भगवते वासुदेवाय। श्रीभगवानुवाच परस्वभावकर्माणि न प्रशंसेन्न गर्हयेत् विश्वमेकात्मकं पश्यन् प्रकृत्या पुरुषेण च परस्वभावकर्माणि यः प्रशंसति निन्दति स आशुभ्रश्यते स्वार्थादसत्यभिनिवेशतः तैजसे निद्रयापन्ने पिण्डस्थो नष्टचेतनः मायां प्राप्नोति मृत्युं वा तद्वन्नानार्थदृक्पुमान् किं भद्रं किमभद्रं वा द्वैतस्यावस्तुनः कियत् वाचोदितं तदनृतं मनसाध्यातमेव च छाया प्रत्याह्वया भासा ह्यसन्तोऽप्यर्थकारिणः एवं देहादयो भावा यच्छन्त्या मृत्युतो भयम् आत्मैव तदिदं विश्वं सृज्यते सृजति प्रभुः त्रायते त्राति विश्वात्मा ह्रियते हरतीश्वरः तस्मान्न ह्यात्मनोऽन्यस्मादन्यो भावो निरूपितः निरूपिते यन्त्रिविधा निर्मूला भातिरात्मनि इदं गुणमयं विद्धि त्रिविधं मायया कृतम् एतद्विद्वान् मदुदितं ज्ञानविज्ञाननैपुणम् न निन्दति न च स्तौति लोके चरति सूर्यवत् प्रत्यक्षेणानुमानेन निगमेनात्मसंविदा आद्यन्तवदसज्ञात्वा निस्सङ्गो विचरेदिह उद्धव उवाच नैवात्मनो न देहस्य संसृतिर्द्रष्टृदृश्ययोः अनात्मस्वदृशोरीश कस्य स्यादुपलभ्यते आत्मा व्ययो गुणः शुद्धः स्वयं ज्योतिरनावृतः अग्निवद्दारुवदचिद्देहः कस्येह संसृतिः श्रीभगवानुवाच यावद्देहेन्द्रियप्राणैरात्मनः सन्निकर्षणम् संसारः फलवांस्तावदपार्थोऽप्यविवेकिनः अर्थे ह्यविद्यमानेऽपि संसृतिर्न निवर्तते ध्यायतो विषयानस्य स्वप्नेनर्थागमो यथा यथा ह्यप्रतिबुद्धस्य प्रस्वापो बह्वनर्थभृत् स एव प्रतिबुद्धस्य न वै मोहाय कल्पते शोकहर्षभयक्रोधलोभमोहस्पृहादयः अहङ्कारस्य दृश्यन्ते जन्म मृत्युश्च नात्मनः देहेन्द्रियप्राणमनोभिमानो जीवोऽन्तरात्मा गुणकर्ममूर्तिः सूत्रं महानित्युरुधेव गीतः संसार आधावति कालतन्त्रः अमूलमेतद्बहुरूपरोपितं मनोवचः प्राणशरीरकर्म ज्ञानासिनोपासनयाशितेन छित्त्वा मुनिर्गां विचरत्यतृष्णः ज्ञानं विवेको निगमस्तपश्च प्रत्यक्षमैतिह्यमथानुमानम् आद्यन्तयोरस्य यदेव केवलं कालश्च हेतुश्च तदेव मध्ये यथा हिरण्यं स्वकृतं पुरस्तात् पश्चाच्च सर्वस्य हिरण्मयस्य तदेव मध्ये व्यवहार्यमाणं नानापदेशैरहमस्य तद्वत् विज्ञानमेतत्त्रियवस्थमङ्गगुणत्रयं कारणकार्यकर्तृ समन्वयेन व्यतिरेकतश्च येनैव तुर्येण तदेव सत्यम् न यत्पुरस्तादुतजन्न पश्चान्मध्ये च तन्न व्यपदेशमात्रम् भूतं प्रसिद्धं च परेण यद्यत्तदेव तत्स्यादिति मे मनीषा अविद्यमानोऽप्यवभासते यो वैकारिको राजससर्ग एषः ब्रह्म स्वयं ज्योतिरतो विभाति ब्रह्मेन्द्रियार्थात्मविकारचित्रम् एवं स्फुटं ब्रह्मविवेकहेतुभिः परापवादेन विशारदेन छित्त्वात्मसन्देहमुपारमेतस्वानन्दतुष्टोऽखिलकामुकेभ्यः नात्मा वपुः पार्थिवमिन्द्रियाणि देवाह्यसुर्वायुजलं हुताशः
मनोन्नमात्रन्धिषणा च सत्त्वमहङ्कृतिः खं क्षितिरर्थसाम्यम् समाहितैः करणैर्गुणात्मभिर्गुणो भवेन्मत्सु विविक्तधाम्नः विक्षिप्यमाणैरुत किन्नु दूषणं घनैरुपेतैर्विगतैरवेः किम् यथा नभो वायुवनलाम्बुभूगुणैर्गतागतैर्वर्तुगुणैर्न सज्जते तथाक्षरं सत्त्वरजस्तमो मलैरहं मतेः संसृतिहेतुभिः परम् तथापि सङ्गः परिवर्जनीयो गुणेषु मायारचितेषु तावत् मद्भक्तियोगेन दृढेन यावद्रजो निरस्येत मनः कषायः यथा मयो साधु चिकित्सितो नृणां पुनः पुनः सन्तुदति प्ररोहन् एवं मनोपक्वकषाय कर्म कुयोगिनं विध्यति सर्वसङ्गम् कुयोगिनो ये विहितान्तरायैर्मनुष्यभूतैस्त्रिदशोपसृष्टैः ते प्राक्तनाभ्यासबलेन भूयो युञ्जन्ति योगं न तु कर्मतन्त्रम् करोति कर्म क्रियते च जन्तुः केनाप्यसौ चोदित आनिपातात् न तत्र विद्वान् प्रकृतौ स्थितोऽपि निवृत्ततृष्णस्वसुखानुभूत्या तिष्ठन्तमासीनमुत व्रजन्तं शयानमुक्षन्तमदन्तमन्नम् स्वभावमन्यत् किमपीह मानमात्मानमात्मस्थमतिर्न वेद यदि स्म पश्यत्यसदिन्द्रियार्थं नानानुमानेन विरुद्धमन्यत् न मन्यते वस्तुतया मनीषी स्वाप्नं यथोत्थाय तिरोदधानम् पूर्वं गृहीतं गुणकर्मचित्रमज्ञानमात्मन्यविविक्तमङ्ग निवर्तते तत्पुनरेक्षयैव न गृह्यतेनापि विसृज्य आत्मा यथा हि भानो हृदयो नृचक्षुषां तमो निहन्यान्न तु सद्विधत्ते एवं समीक्षा निपुणा सती मे हन्यात्तमिस्रं पुरुषस्य बुद्धेः एष स्वयं ज्योतिरजो प्रमेयो महानुभूतिः सकलानुभूतिः एको द्वितीयो वचसां विरामे येनेषिता वागसवश्चरन्ति एतावानात्मसम्मोहो यद्विकल्पस्तु केवले आत्मनृते स्वमात्मानमवलम्बो न यस्य हि यन्नामाकृतिभिर्ग्राह्यं पञ्चवर्णमबाधितं व्यर्थेनाप्यर्थवादो यन्द्वयं पण्डितमानिना योगिनोपक्वयोगस्य युञ्जतः कायवुत्थितैः उपसर्गैर्विहन्येत तत्रायं विहितो विधिः योगधारणया कांश्चिदासनैर्धारणान्वितैः तपोमन्त्रौषधैः कांश्चिदुपसर्गान् विनिर्दहेत् कांश्चिन्ममानुध्यानेन नाम सङ्कीर्तनादिभिः योगेश्वरानुवृत्त्या वा हन्यादशुभदाञ्छनैः केचिद्देहमिमं धीराः सुकल्पं वयसि स्थिरं विधाय विविधोपायैरथ युञ्जन्ति सिद्धये न हि तत्कुशलादृत्यं तदायासो ह्यपार्थकः अन्तवत्वाच्छरीरस्य फलस्येव वनस्पतेः योगन्निषेवतो नित्यं कायश्चेत् कल्पतामि यात् तच्छ्रद्दध्यान्नमतिमान् योगमुत्सृज्य मत्परः योगचर्यामिमां योगे विचरन्मदपाश्रयः नान्तरायैर्विहन्येत निःस्पृहः स्वसुखानुभूः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धेष्टाविंशोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनम् गोविन्द गोविन्द।